श्रीमते रामानुजाय नमः। अथ सप्तमोऽध्यायः। शौनक उवाच निर्गते नारदे सूत भगवान् बादरायणः श्रुत्वांस्ततः विप्रेतं ततः किम् अकरोत् विभुः। निर्गते नारदे सूत भगवान् बादरायणः श्रुत्वांस्ततः विप्रेतं ततः किम् अकरोत् विभुः। सूत उवाच ब्रह्मनद्यां सरस्वत्यामाश्रम पश्चिमे तटे शम्या प्रासीति प्रोक्त ऋषीणां सत्रवर्धनः। तस्मिन् स्व आश्रमे व्यासो बदरीषण्डमण्डिते आसीनोपस्पृश्य प्रणिदध्यौ मनः स्वयं भक्तियोगेन मनसि सम्यक् प्रणिहिते मले अपश्यत् पुरुषं पूर्णं मायाञ्च तदपाश्रयं या सम्मोहितो जीव आत्मानं त्रिगुणात्मकं परोपि मनुतेनर्थं तत्कृतं चाभिपद्यते। अनर्थोपशमं साक्षात् भक्तियोगमदोक्षदे लोकस्याजानतो विद्वांश्चक्रे सात्वतसंहितां यस्यां वै श्रूयमाणायां कृष्णे परमपुरुषे भक्तिरुत्पद्यते पुंसः शोकमोहभयापहा। स संहितां भागवतीं कृत्वानुक्रम्य चात्मजं शुकम् अध्यापयामास निवृत्तिनिरतं मुनिः। शौनक उवाच स वै निवृत्तिनिरतः सर्वत्रोपेक्षको मुनिः कस्य वा बृहतीमेताम् आत्मारामः समभ्यसत्। सूत उवाच आत्मारामाश्च मुनियो निर्ग्रन्थाप्युरुक्रमे कुर्वन्त हेतुकीं भक्तिम् इत्थं भूतगुणो हरिः हरेर्गुणाक्षिप्तमतिर्भगवान् बादरायणिः अध्यगान् महदाख्यानं नित्यं विष्णुजनप्रियः परीक्षितोऽथ राजर्षिर्जन्मकर्मविलापनं संस्थां च पाण्डुपुत्राणां वक्षे कृष्णकतोदयं यदा मृधे कौरवसृञ्जयानां वीरेष्वथो वीरगतिं गतेषु वृकोदरा विद्ध गदाभिमर्श भग्नोरुदण्डे धृतराष्ट्रपुत्रे भर्तृप्रियं द्रौणीति स्म पश्यन् कृष्णासुतानां स्वपतां शिरांसि उपाहरद्विप्रियमेव तस्य जुगुप्सितं कर्म विगर्हयन्ति माता शिशूनां निधनं सुतानां निशम्य घोरं परितप्यमाना तदा रोदद् बाष्पकलाकुलाक्षी तां सान्त्वयन्नाह किरीटमाली तदा शुचसे प्रमृजामि भद्रे यद्ब्रह्मबन्धो शिर आततायिनः गाण्डीवमुक्तैर्विशिखैरुपाहरे त्वाक्रम्य यत्स्नास्यसि दग्धपुत्रा इति प्रियां बल्गुविचित्रजल्पैः स सान्त्वयित्वाच्युतमित्रसूतः अन्वाद्रवदंशित उग्रधन्वा कपिध्वजो गुरुपुत्रनथेन तमापतन्तं स विलक्ष्य दूरात् कुमारहोद्विग्नमनारथेन पराद्रवत्प्राणपरी सुरुर्व्यां यावद्गमं रुद्रभयाद्यथाकः यथा शरणम् आत्मानम् ऐक्षत श्रान्तवाजिनम् अस्त्रं ब्रह्मशिरोमेने आत्मत्राणं दुजात्मजः अथोपस्पृश्य सलिलं सन्ददे तत्समाहितः अजाननपि संहारं प्राणकृच्छ उपस्थिते ततः प्रादुष्कृतं तेजः प्रचण्डं सर्वतो दिशं प्राणापदम् अभिप्रेक्ष्य विष्णुं जिष्णुरुवाचः अर्जुन उवाच कृष्ण कृष्ण महाबाहो भक्तानामव्यङ्कर त्वमेको दह्यमानानाम् अपवर्गोऽसि संसृते त्वम् आद्यपुरुषः साक्षादीश्वरः प्रकृते परः मायां विदस्य चिच्छक्त्या कैवल्ये स्थित आत्मनि स एव जीवलोकस्य मायामोहितचेतसः विदत्से स्वेन वीर्येण श्रेयो धर्मादिलक्षणं तथायं चावतारस्ते भुवो भारजिहीर्षया स्वानाञ्चानन्यभावानां अनुध्यानाय चासकृत किमिदं स्वित्कुतो वेति देवदेवं न वेद्म्यहं सर्वतोमुखमायाति तेजः परमदारुणं श्रीभगवानुवाच वेथेदं द्रोणपुत्रस्य ब्राह्ममस्त्रं प्रदर्शितं नैवासो वेदसंहारं प्राणबाधोपस्थिते न ह्यस्यान्यतमं किञ्चिदस्त्रं प्रत्यवकर्षणं जह्यस्त्रतेज उन्नद्धम् अस्त्रज्ञो ह्यस्त्रतेजसा। सूत उवाच श्रुत्वा भगवता प्रोक्तं फाल्गुनपरवीरः स्पृष्ट्वापस्तं परिक्रम्य ब्राह्मास्त्रं सन्दधे सन्निहत्यान्योन्यम् उभयोस्तेजसी शरसंवृते आवृत्य रोदसी कञ्च ववृदार्तेर्कवह्निवत् दृष्ट्वास्तेजसु तयोस्त्रीलोकान् प्रदहन्महत् दह्यमाना प्रजा सर्वा सांवर्तकम् अमंसत प्रजोपद्रवमालक्ष्य लोकव्यतिकरं च तं मतं च वासुदेवस्य सञ्जहारार्जुनोद्वयं तत आसाद्य तरसा दारुणं गौतमीसुतं भवन्दामर्श तां राक्षः पशुं रशनया यथा शिबिरायन्नीशन्तं रज्वा बध्वा रिपुम्बलात् प्राहार्जुनं प्रकुपितो भगवानम्बुजेक्षणः मैनं पार्थार्हसि त्रातुं ब्रह्मबन्धुम् इमं जहि यो सावनागसः सुप्तान् अवधीन् निशि बालकान् मत्तं प्रमत्तम् उन्मत्तं सुप्तं बालं स्त्रियं जडं प्रपन्नं विरथं भीतं न रिपं हन्ति धर्मवित् स्वप्राणां यः परप्राणे प्रपुष्णाद्यघृणः खलः तद्वदस्तस्य हि श्रेयो यद्दोषाद् यात्यदः पुमान् प्रतिश्रं च भवता पाञ्चाली शृण्वतो मम आहरिष्ये शिरस्तस्य यस्ते मानिनी पुत्रः यद् तदसौ बध्यतां पाप आततायात्मबन्धुः भर्तुश्च विप्रियं वीर कृतवान् कुलपांसनः। सूत उवाच एवं परीक्षता धर्मं पार्थकृष्णेन चोदितः नैच्छद्धन्तुं गुरुसुतं यद्यप्यात्महनं महत् अथोपेत्य स्वशिबिरं गोविन्दप्रियसारथिः
न्यवेद्यत्तं प्रियायै शोचन्त्या आत्मजान् हतान् तथा हृतं पशुवत् पाशबद्धम् अवान्मुखं कर्मजुगुप्सितेन निरीक्ष्य कृष्णापकृतं गुरोः सुतं वामस्वभावाकृपयाननाम च उवाच चासहन्त्यस्य बन्धनानयं सति मुच्यतामेष ब्राह्मणो नितरां गुरुः स रहस्यो धनुर्वेदः स विसर्गोपसंयमः अस्त्रग्रामश्च भवता शिक्षितो यदनुग्रहात् स एष भगवान् द्रोणः प्रजारूपेण वर्तते तस्यात्मनोऽर्थं पत्न्यास्ते नान्वगाद्वीरसूः कृपि तद्धर्मज्ञ महाभाग भवद्भिर्गौरवं कुलं वृजिनं नार्हति प्राप्तुं पूज्यं वन्द्यम् अभीक्ष्णशः मा रोदीदस्य जननी गौतमीपतिदेवता यथाहं मृतवत्सार्ता रोदिम्यश्रुमुखी मुहुः यै कोपितं ब्रह्मकुलं राजन्यैरजितात्मभिः तत्कुलं प्रदहत्याशु सानुबन्धं शुचार्पितं सूत उवाच धर्मं न्यायं सकर्णं निर्विलीकं समं महत् राजा धर्मसुतो राज्ञाः प्रत्यनन्दद्वचोद्विजाः नकुलसहदेवश्च यूधानो धनञ्जयः भगवान् देवकीपुत्रो ये चानीयाशयोषितः तत्राहामर्षितो भीमस्तस्य श्रेयान्वध स्मृतः न भर्तुरात्मानश्चार्थे योहन् सुप्तान् शिशून् वृथा निशम्य भीमगतितं द्रौपद्याश्च चतुर्भुजः आलोक्यवदनं सख्युर् इदमाह हसन्निव श्रीभगवानुवाच ब्रह्मबन्धुर्न हन्तव्य आततायिवधार्हनः मयि वो भयम् आम्नातं परिपाह्यनुशासनं कुरु प्रतिश्रुतं सत्यं यत्तत् सान्त्वयता प्रियञ्च भीमसेनस्य पाञ्चाला मह्यमेव च सूत उवाच अर्जुनः सहसाज्ञाय हरेर्हार्दम् अथासिना मनिञ्जहार मूर्धन्यं द्विजस्य सह मूर्धजं विमुच्य रशनाबद्धं बालहत्याहतप्रभं तेरसा मृणाहीनं शिबिरान् निर्यापयत् वपनं द्रविणादानं स्थानान् निर्यापनं तथा एष हि ब्रह्मबन्धूनां वदो नान्योऽस्ति दैहिकः पुत्रशोकातुरा सर्वे पाण्डवा सह कृष्णया स्वानां व्रतानां यत्कृत्यं चक्रुर्निर्हणादिकं पुत्रशोकातुरा सर्वे पाण्डवाः सह कृष्णया स्वानां व्रतानां यत्कृत्यं चक्रुर्निर्हरणादिकं हरिः ओम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे 7मोऽध्यायः सर्वं श्रीकृष्णार्पणमस्तु।